ॐ श्रीं ह्रीं क्लीं त्रिभुवनमहालक्ष्मै अस्माकं दारिद्र्यनाशय प्रचुरधनं देहि देहि क्लीं ह्रीं श्रीं ॐ ह्रीं श्रीं ह्रीं क्लीं त्रिभुवनमहालक्ष्मै अस्माकं दारिद्र्यनाशय प्रचुरधनं देहि देहि क्लीं ह्रीं श्रीं ॐ श्रीं ह्रीं क्लीं त्रिभुवनमहालक्ष्मै अस्माकं दारिद्र्यनाशय प्रचुरधनं देहि देहि क्लीं ह्रीं श्रीं ॐ श्रीं ह्रीं क्लीं त्रिभुवनमहालक्ष्मै अस्माकं दारिद्र्यनाशय प्रचुरधनं देहि देहि क्लीं ह्रीं श्रीं ॐ श्रीं ह्रीं क्लीं त्रिभुवनमहालक्ष्मै अस्माकं दारिद्र्यनाशय प्रचुरधनं देहि देहि क्लीं ह्रीं श्रीं ॐ श्रीं ह्रीं क्लीं त्रिभुवनमहालक्ष्मै अस्माकं दारिद्र्यनाशय प्रचुरधनं देहि देहि क्लीं ह्रीं श्रीं ॐ श्रीं ह्रीं क्लीं त्रिभुवनमहालक्ष्मै अस्माकं दारिद्र्यनाशय प्रचुरधनं देहि देहि क्लीं ह्रीं श्रीं ॐ श्रीं ह्रीं क्लीं त्रिभुवनमहालक्ष्मै अस्माकं दारिद्र्यनाशय प्रचुरधनं देहि देहि क्लीं ह्रीं श्रीं ॐ श्रीं ह्रीं क्लीं त्रिभुवनमहालक्ष्मै अस्माकं दारिद्र्यनाशय प्रचुरधनं देहि देहि क्लीं ह्रीं श्रीं ॐ श्रीं ह्रीं क्लीं त्रिभुवनमहालक्ष्मै अस्माकं दारिद्र्यनाशय प्रचुरधनं देहि देहि क्लीं ह्रीं श्रीं ॐ श्रीं ह्रीं क्लीं त्रिभुवनमहालक्ष्मै अस्माकं दारिद्र्यनाशय प्रचुरधनं देहि देहि क्लीं ह्रीं